ॐ गणगणपतये नमः नमस्कार आपण श्रवणकृत आत् गणेशस्तोत्र नमस्ते गणनाथाय ब्रह्मणे ब्रह्मरूपिणे अनाथानां प्रणाथाय विघ्नेशाय नमो नमः ज्येष्ठराजाय देवाय देवदेवेशमूर्तय अनादये परेशाय जातिपूजाय ते नमः सर्वपूजाय सर्वेषां सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेशाय नमो नमः गजाकाराय स्वरूपाय गजाकारमयाय ते गजमस्तकधाराय गजेशाय नमो नमः आदिमध्यान्तभावाय स्वानन्दपतये नमः आदिमध्यान्तहीनाय त्वादिमध्यान्तगायते सिद्धिबुद्धिप्रदात्रे च सिद्धिबुद्धिविहारिणे सिद्धिबुद्धिमयायैव ब्रह्मिषाय नमो नमः शिवाय शक्तये चैव विष्णवे भानुरूपिणे मायिनां माययानात् मोहदाय नमो नमः किञ्चित्ौमि त्वां गणाधीश यत्र वेदादयोपरे योगिनः शान्तिमापन्ना अत स्वां प्रणमाम्यहम् रक्ष मं गर्भदुःखा त्वं त्वामेव शरणागतं जन्म मृत्युविहीनं वै कुरुष्व ते पदप्रियं